एक परफेक्ट शुरुआत। और LIC हर पल आपके साथ। मौनं सर्वार्थ साधनम्। ओडिशा राज्ये बेरहामपुर नाम स्थाने अथ पुर्यामपि वेदपाठशाला द्वयं शोभते तराम्। सङ्गणकार्थं किम् अपेक्षितं? नियमाः तत्र पूर्णरूपेण संस्कृताः स्युः, संस्कृता इति परिष्कृताः स्युः। नियमे कापि त्रुटिः न स्यात्। यतोहि यन्त्रं सङ्गणकं किम् अस्ति? यन्त्रम् अस्ति। यन्त्रं यद् वयं वदिष्यामः तत् यन्त्रम् अवगम्यते। चलते चलते मेरे ये गीत याद रखना, कभी अलविदा ना कहना, कभी अलविदा ना कहना। मनः प्रसादः सौम्यत्वं मौनमात्म विनिग्रह भाव संशुद्धिरित्येतत् तपो मानसमुच्यते। कामक्रोध लोभ मोहादि मल निवृत्ताः प्रेयांसः दर्शकाः भवद्भ्यः सर्वेभ्यः मुकुलस्य नमनाञ्जलयः। सर्वलोकहितैषिणः सौम्य सौमनस्य भावयुक्ताः च प्रियप्रेक्षकाः दीप्तेः अपि स्वीकुर्वन्तु सादरम् अभिवन्दनम्। मुकुल, अहं मन्ये यत् मनसि शान्तिरेव अन्तर्शक्तिं जागरयति। एतया अन्तःशक्त्या सम्प्रेरितः एव मानवः मौन साधनायाः महत्त्वम् अधिगच्छति। सर्वथा सत्यम्। इन्द्रिय संयमस्य आध्यात्मिकोपलब्धीनां च सर्वोत्तमं साधनं हि मौनालम्बनम्। वस्तुतः भयोत्पादितं मौनं जडताः संयमजन्यं मौनं च साधुतायाः प्रतीकभूतम्। किं वदामः अधिकं? मौनस्य एतदेव माहात्म्यं सम्यक् प्रतिपादयति अद्यतनं सुभाषितमेतत्। आत्मनो मुखदोषेण बध्यन्ते शुकसारिका, बकास्तत्र न बध्यन्ते, मौनं सर्वार्थ साधनम्। अपने मुख के दोष के कारण अर्थात मुंह बंद ना रखने के कारण तोता कोयल आदि पिंजरों में बंध जाते हैं, पर बगुलों के साथ ऐसा कभी नहीं होता। वस्तुतः मौन रहना या आवश्यकता पड़ने पर ही बोलना सभी प्रयोजनों को सिद्ध करता है। For the lack of control over constant chirruping, parrot and nightingale get trapped in cages, while the heron, which remains silent, never gets trapped. Hence, it is essential in life to remain silent and speak only when necessary. साधु सुभाषितं स्वशक्तेः सम्यक् निग्रहणाय नियोजित क्रियासु च तस्याः क्रियान्वयनाय हि मौनम् आवश्यकम्। वस्तुतः जीवनचक्रे तु मानवः न केवलं स्वसम्बद्ध घटनाः दृष्ट्वा अनुभवं प्राप्नोति, अपि तु वैश्विक घटनाक्रमेण अपि तस्य व्यक्तित्वे परिवर्तनानि भवन्ति। सत्यं। तर्हि तमेव अनुभवं प्राप्तुं वयं सन्नद्धाः। भवन्तः अपि ध्यानेन शृण्वन्तु जागतिक घटनाक्रमं प्रवाही वार्ता प्रभागे अस्मिन्। प्रधानमंत्री नरेंद्र मोदी स्वीय संसदीय क्षेत्रे वाराणस्यां प्रसिद्धे विश्वनाथ मन्दिरे पूजनं कृतवान्। उत्तर प्रदेश विधानसभा निर्वाचनस्य अन्तिमचरणगतात् मतदानात् प्राक् प्रधानमंत्री वाराणस्यां मार्गीय पदयात्रायां सम्मिलितः सन् जनसमूहम् अभिवन्दितवान्। यूक्रेन रूसयोः मध्ये संघर्षः तीव्रीभूतः। एतेन संघर्षेण तत्र जनधनविषयाः व्यापकतया क्षतिग्रस्ताः भूताः। साम्प्रतं यावत् अनेकानि नगराणि क्षतिग्रस्तानि सञ्जातानि।
पूर्वदिग्भागीय यूक्रेनस्य अनेकेषु नगरेषु अधिग्रहणपरकघोषणानां मध्ये रूसदेशः सततं तत्र अग्रे प्रवर्धमानः। यूक्रेन देशे परिस्थितिबद्धान् भारतीय नागरिकान् स्वदेशं प्रत्यानेतुम् ऑपरेशन् गंगा इत्येतद् अभियानं युद्धस्तरे प्रचाल्यते। साम्प्रतं यावत् सहस्राधिकसंख्याकाः छात्राः स्वदेशं प्रत्यानीताः। ऑपरेशन् गंगा इत्याख्ये अभियाने भारतीय वायुसेनायाः सहयोगः अपि प्राप्यते। युद्धानन्तरं सहस्रशः जनाः यूक्रेनतः पलायिताः सन्ति। प्रधानमन्त्री नरेन्द्र मोदी वाराणस्यां यूक्रेनतः प्रत्यावर्तितैः भारतीयैः छात्रैः सह सम्मिल्य तेषां कुशलक्षेमं ज्ञातवान्। यूक्रेनतः प्रत्यावर्तिताः छात्राः प्रधानमन्त्रिणा सह स्वीयानुभवान् विनिमयीकृतवन्तः। प्रधानमन्त्रिणा प्रोक्तं यत् विगतप्रशासनानां दोषपूर्णनीतिभिः भारतीयाः छात्राः विदेशेषु अध्ययनाय विवशाः सन्ति। यूक्रेन देशे प्रवर्तितायां संघर्षस्थित्यां संयुक्तराज्यामेरिकीयः राष्ट्रपतिः जो बाइडेन रूसदेशाय वायवीयक्षेत्रपिधानस्य समुद्घोषणां कृतवान्। जो बाइडेन यूक्रेन देशं यथासम्भव साहाय्यार्थं समाश्वासितवान्, परं तत्र यूक्रेन देशे स्वीयसैन्यप्रेषणाय न्यक्कृतवान्। जर्मनी देशीयः चान्सलर् इति पदे आसीनः ओलाफ् स्काल्ड् इत्येषः प्रोक्तवान् यत् नाटो इत्येतेन समूहेन रूसदेशे आक्रमणं न विधास्यते। उत्तरप्रदेशे विधानसभा निर्वाचनानन्तर्गतस्य षष्ठचरणस्य मतदानं शान्तिपूर्णरीत्या सम्पन्नम्। अन्तिमे षष्ठे चरणे 10 जनपदानां 57 संख्याकेषु आसन्देषु मतदानक्रमे मतदातृषु उत्साहः दरीदृष्टः। निर्वाचनायोगेन मतदानाय सर्वाः सज्जाः सम्पूरिताः आसन्। सप्तमचरणस्य मतदानं 7मे दिनाङ्के भविष्यति। राज्ये मतगणना च 10मे दिनाङ्के भवेत्। केन्द्रीय स्वास्थ्यमन्त्री मनसुख माण्डवीयाः दिल्ल्यां जनौषधि जागरणाभियानम् आलक्ष्य प्राचीनदुर्गे हेरिटेज वॉक इत्येतस्मिन् कार्यक्रमे भागं गृहीतवान्। मासस्य एतस्य प्रथमदिनाङ्कात् सप्तमदिनाङ्कपर्यन्तं देशे जनौषधि सप्ताहः आमान्यते। अनेके युवानः जनौषधि समङ्कितम् अर्धबाहुकं वस्त्रं धारयित्वा हेरिटेज वॉक इत्येतस्मिन् कार्यक्रमे भागं गृहीतवन्तः। निश्चयेन बहुविध प्रयासैः साक्ष्य संकलनं कृत्वा एव अस्मत् समक्षं वार्ताः प्रस्तूयन्ते अस्माकं वार्ताहरादिभिः। इदानीमपि भारते बहुषु राज्येषु क्षेत्रेषु च गुरुकुलानि सन्ति यत्र तादृशी एव स्नेहमयी परम्परा अस्ति सञ्चाल्यमाना। न केवलम् एतत् अपि तु आधुनिकविषयाः अपि अत्र पाठ्यन्ते। प्रिय प्रेक्षकाः, प्रस्तूयते ओडिशा राज्यस्य संस्कृत गुरुकुलानि आधृत्य विशेषवृत्तम् एतत्। सूचना प्रौद्योगिकीयः एष हि कालखण्डः साम्प्रतिकः यत्र सर्वत्र एव शिक्षा सामाजिकान्तर्जालमाध्यमेन आधुनिकसौविध्यसम्पन्नैः चलदूरभाषयन्त्रैः च अस्ति सञ्चाल्यमाना। तत्र च ओडिशा राज्यस्थे पारम्परिके 2 शिक्षणसंस्थाने विशेषतः स्तः उल्लेखनार्हे। तत्र ओडिशा राज्ये बेरहामपुर नाम स्थाने अथ पुर्यामपि वेदपाठशालाद्वयं शोभतेतराम्। अत्र हि युवजनाः ऋग्यजुः सामाथर्वाख्यान् वेदान् पठन्ति, तदपि प्राक्तनगुरुकुलशैल्याम्। मुख्यधारायाः शिक्षणप्रक्रियया सममेव छात्रान् अभ्युन्नेतुं ते हि वेदाध्यापनपुरस्सरम् आङ्ग्लं, गणितं, विज्ञानं, सामाजिकविज्ञानं, संस्कृतम् अथ प्रादेशिकी भाषा ओडिया इत्यपि प्रपाठ्यन्ते। तावत् एतत्तु सुविज्ञातमेव यत् उज्जैनस्थं महर्षि सान्दीपनी राष्ट्रीय वेद विद्या प्रतिष्ठानं शिक्षा मंत्रालयाधीनः स्वतन्त्रः शैक्षणिक निकायः अस्ति। एतेन एव शासितम् ओडिशा राज्यस्थम् एतत् पाठशालाद्वयं वेदभूषणं वेदविभूषणम् इति विद्यालयीयम् उपाधिद्वयं प्रददाति। एतयोः उपाध्योः स्तरः 10-12 कक्षयोः उपाधिभ्यां समत्वं स्थापयति इति तु अवधेयास्पदतथ्यम्। अत्र आवासीय सौविध्ययुतयोः पाठशालयोः निःशुल्कम् अध्यापनं क्रियते। तत्रापि प्रतिमासं छात्रेभ्यः 1000 रूप्यकाणि अपि छात्रवृत्तिरूपेण प्रदीयन्ते। दशकद्वयपुरातन्यां हि बेरहामपुरस्थवेदपाठशालायाम् 58 छात्रेभ्यः दिवसारम्भः भवति सूक्तिसमुद्घोषैः मन्त्रजापैश्च।
ततः आप्रातः कालात् रात्रेः 9:30 अध्ययनाध्यापनकालः एव प्रचलति अत्र। तावत् सायंकाले तु आरार्तिकं श्लोकपाठः, पारम्परिकक्रीडा, संगीतं च क्रमशः आयोज्यते, शिक्ष्यते च। अपरत्र पुरीस्थ वेदपाठशाला हि सम्प्रति 70 छात्रसमन्विता राजते। अत्र अपि वेदाध्यापनेन सह समे अपि आधुनिकाः मुख्यविषयाः प्रपाठ्यन्ते। एकैकः बालः अत्रत्यः आधुनिकशिक्षणप्रणाल्यनुगुणमेव एकं वेदं स्वीकृत्य स्वप्रतिभाम् अस्ति विकासयन्। वेदों में ही सारी भाषाओं का ज्ञान छिपा हुआ है, सारी संस्कृति है, सारे विज्ञान है, और समय समय पर पंडित लोग इसका जो है उपाख्यान करते रहते हैं। इसलिए वैज्ञानिक भी जानते हैं कि वेद ही मूल है, वेद में ही सारी भाषाओं का समाहित है, समावेश है। वेद का उड़ीसा में वेद का कुछ उन्नति पहले की था, पहले 2-3 छात्र नहीं मिलता था, अभी सहस्र वर्ष में, अभी हजारों से 10,000 छात्र अभी उड़ीसा में अध्ययन करते। यस्य निश्वसितं वेद यो वेदेभ्यो खिलं जगत् निर्ममेतमहं वन्दे विद्यातीर्थमहेश्वरम्। शिक्षकाः मन्वते यद् आङ्ग्लमाध्यमिकानां विद्यालयानाम् अतिशयवृद्धिवशात् अपि वैदिकम् अध्ययनं सम्पादयितुं जनेषु रुचिः संरक्षिता अस्ति इत्यस्य निदर्शनम् अत्र जायते। जया सिन्हा कृतं, नारायण दत्तानोदितं वार्तावलिवृत्तं डीडी न्यूज़। मुदिताः वयम् एतेन वृत्तेन गौरवशालिनी एषा भाषा सदैव भवेत् प्रवाहमयी अस्माकं संस्कृतौ। एतस्याः भाषायाः अभिनव सौन्दर्यमेव सदा विदुषाम् आकर्षणकारणम् अस्ति। सत्यम्, अत एव तु संगणकक्षेत्रीयाः अपि विद्वांसः पूर्णमनोयोगेन एतां भाषां पठन्ति, प्रयोगमपि कुर्वन्ति स्वक्षेत्रे। अवगतं मया स्वकार्यक्षेत्रे अपि च स्वनाम्नि यया संस्कृतप्रयोगः कृतः सा एव डॉक्टर सुखदा अस्ति, अद्यतनी त्रिज्या प्रभागान्तरवर्तिनी संस्कृतानुरागिणी। प्रस्तुमः तया सह एव सम्पादितं साक्षात्काराङ्कनम्। प्रियाः दर्शकाः, अद्य अस्माभिः साकं संवादार्थम् उपस्थिता अस्ति डॉक्टर सुखदा, या हि भारतीय प्रौद्योगिकी संस्थाने अध्यापनरता अस्ति। महोदय, वार्तावली परिवार पक्षतः अहं भवत्याः हार्दं स्वागतं करोमि, नमस्करोमि। धन्यवादः महोदय। महोदय, अहं प्रष्टुम् इच्छामि यत् भवती गुरुकुले अर्थात् पारम्परिकरीत्या अधीतवती, तर्हि ततः आरभ्य अत्र प्रौद्योगिकी संस्थाने अध्यापन दायित्वपर्यन्तं भवत्याः या जीवनयात्रा अस्ति तस्मिन् विषये अस्मद्दर्शकान् बोधयतु। गुरुकुले यदि गुरुकुलम् इति वदामश्चेत् तदपि रामायणे महाभारते वा यादृशं गुरुकुलं दृश्यते तादृशे पारम्परिकगुरुकुले मम अध्ययनम् अभवत्। तत्र अहं 6ठां कक्षायां प्रवेशं कृतवती। मम पिता तत्र प्रवेशितवान् माम्। तत्र संस्कृतम् अधीतवती, मया बहूनि वस्तूनि दृष्टानि। तत्र इदमपि जातं यत् संस्कृतं सङ्गणकाय अत्यन्त उपयोगी भाषा रूपेण वर्तते। तर्हि ममापि सर्वदा रुचिः भवति स्म इदं सङ्गणकाय कथम् इदं सर्वाधिकम् उपयोगित्वेन वर्तते इति। तर्हि शोधस्य रुचिः ततः जागृता। पुनश्च तत्रैव हैदराबादे एकं IIIT हैदराबाद इति नाम्ना प्रौद्योगिकी संस्थानमस्ति। तत्र अस्माकं प्रोफेसर् विनीत चैतन्य इति महोदयेन सह, महान् सन्तः सः, बहु जानवृद्धश्च, तेन सह सम्पर्कः जातः। तत्र वयं कस्मिंश्चित् प्रोजेक्ट् मध्ये कार्यं कर्तुं तत्र गताः।
तर्हि तत्र विशेषरूपेण जातं यत् कथं संस्कृतं सङ्गणकाय उपयोगी वर्तते इति। ततः पुनः इयं यात्रा आरब्धा। तत्रैव पुनः मया विद्यावारिधि PhD अपि कृता। तत्रापि संस्कृतस्य एव उपयोगः सङ्गणके कृतम् अस्माभिः भाषानुवादार्थं। तर्हि PhD अनन्तरं पुनः किमपि कार्यमपि कर्तव्यम् आसीत् कुत्रचित्। तर्हि तस्यामेव अन्वेषणप्रक्रियायाम् IIT BHU मध्ये मम अत्र सहायकाध्यापकरूपेण अत्र मया जायिन् कृतम्। इतः पूर्वं मया चिन्मय विश्वविद्यालये अपि किञ्चित् कालं कार्यं कृतम् आसीत्। तर्हि इत्थम् इयं यात्रा प्रचलिता। साधु। महोदय, भारतीय प्रौद्योगिकी संस्थानेषु संस्कृतस्य अध्ययनं भवति। अहं तस्य संस्कृतशिक्षणस्य प्रारूपविषये किञ्चित् ज्ञातुम् इच्छामि। प्रौद्योगिकी संस्थाने संस्कृतस्य अध्ययनम् अध्यापनं भवति, परन्तु केवलं भाषारूपेण एव न भवति। भाषारूपेण अपि शिबिराणि चलन्ति, संस्कृतभारत्याः शिबिराणि चलन्ति। तत्रत्याः अध्यापकाः अपि कक्षाः चालयन्ति, परन्तु तावदेव पर्याप्तं न। प्रायोगिकं ज्ञानम् अपेक्षते। अप्लैड् संस्कृतम् अपेक्षितं भवति। संस्कृतभाषायाः व्याकरणं यदस्ति तत् केवलं संस्कृतस्य व्याकरणमिति न, तत्र तद् भाषामात्रस्य व्याकरणमस्ति। संस्कृतं तु पाणिनिना उदाहरणरूपेण तत्र स्वीकृतम् इति विज्ञातव्यम् अस्माभिः। परन्तु ये सिद्धान्ताः पाणिनिना स्वीय व्याकरणे लिखिताः ते भाषानिरपेक्षाः, संस्कृतार्थमेव न। ते सार्वभौमाः, सर्वभाषाः तत्र सर्वाभ्यः भाषाभ्यः ते उपयोगिनः। ये विद्याः संस्कृतभाषायां सन्ति तेषाम् उपयोगः अस्माभिः कर्तव्यः। अप्लैड् नालेज्, प्रायोगिकं विज्ञानम् अत्र अपेक्षितं भवति। तथा बहव्यः विद्याः तत्र सन्ति संस्कृतभाषायां निहिताः, तेषाम् उपयोगः अत्र कर्तव्यः। यतोहि संस्कृतभाषा एवं नास्ति यत् आङ्ग्लभाषायां विज्ञानं वर्तते तत्र बहु नवीनं, कियत् पुरातनं, 100-200-3 वा वर्षपुरातनं। परन्तु अस्माकं संस्कृति यदि सङ्कल्पपाठं स्मरामश्चेत् 1,97 कोटि तावत् पुरातनम् अस्माकं ज्ञानविज्ञानपरम्परा अस्ति। तर्हि तत्र महत् चिन्तनं जातं पूर्वमेव, तस्य उपयोगः अस्माभिः कर्तव्यः। परन्तु केवलं तावता एव तु न भविष्यति, आधुनिकज्ञानविज्ञानस्य अपि तत्र ज्ञानं स्यात्, परिचयः स्यात्। तर्हि उभयोः सम्मेलनेन किमपि भवितुमर्हति। महोदय, भवत्याः अध्ययनाध्यापनक्षेत्रं सङ्गणकीयभाषाविज्ञानमस्ति, अतः प्रष्टुकामः अस्मि यत् अस्माभिः श्रुतं, भवती सद्य एव उक्तवती यत् सङ्गणकस्य कृते संस्कृतभाषा सर्वथा उपयुक्ता भाषा अस्ति। तथ्यमिदं कियत् सत्यम् अस्ति? अस्मिन् क्षेत्रे कियत् शोधकार्यं प्रचलत् अस्ति इदानीम्? इदं तथ्यं यत् सङ्गणकार्थं संस्कृतं सर्वोपयुक्ता भाषा पूर्णरूपेण सत्यमस्ति। पूर्णरूपेण सत्यमस्ति, तेन सहैव इदम् अक्षरशः सत्यं न। अक्षरशः सत्यम् इति संस्कृतं वयं सङ्गणकं शिक्षयामश्चेत् संस्कृतम् अवगम्स्यते इति चेत् न। संस्कृते भाषाविज्ञानस्य ये सिद्धान्ताः सन्ति, तान् सिद्धान्तान् यदि वयं सङ्गणकं शिक्षयामश्चेत् भाषायाः उपरि अस्माकं कमाण्ड् भवति। किं वक्तुं शक्यते यत् तत् पूर्णरूपेण उपयुक्तं किमपि काचित्
अपि तत्र त्रुटि न स्यात् इत्येवं विधं तत् ज्ञानं भवति। तर्हि ते सिद्धान्ताः, भाषा सम्बन्धिनः ये सिद्धान्ताः पारंपरिक या अथवा इंडियन ग्रामेटिकल ट्रेडिशन ऋषिभिः ये उक्ताः ते सर्वथा उपयोगिनः। तेषाम् उपयोगः सङ्गणके करणीयं भवति। सङ्गणकार्थं किम् अपेक्षितं? नियमाः तत्र पूर्णरूपेण संस्कृताः स्युः, संस्कृता इति परिष्कृताः स्युः, नियमे कापि त्रुटिः न स्यात्। यतोहि यन्त्रं सङ्गणकं किम् अस्ति? यन्त्रम् अस्ति। यन्त्रं यद् वयं वदिष्यामः तत् यन्त्रम् अवगम्स्यते। मुख्यं सिद्धान्तं तु इदमेव अस्ति, संस्कृतभाषामात्रेण यावद् उपयोगी वर्तते ततोपि अधिकं संस्कृतभाषायां यद् ज्ञानविज्ञानं वर्तते तदुपयोगी। तत्र अस्माकं विशेषं ध्यानं दातव्यम्। संस्कृतभाषायां निहितं ज्ञानं विज्ञानं सङ्गणकार्थम् अथवा केवलं सङ्गणकार्थमेव न, संसारस्य कस्मिन्नपि क्षेत्रे पश्यतु तस्मिन् क्षेत्रे तदुपयोगी। महोदय, इदानीं भवत्याः अनुसन्धानस्य विषयः कः वर्तते? इदानीं मम हिंदी भाषातः पुनः अत्र संस्कृतभाषायाः सिद्धान्तान् वयम् उपयुञ्ज्महे। तर्हि तस्य हिंदी भाषातः आङ्ग्लभाषायाः अनुवादम् इति वक्तुं शक्यते, परं तद् अनुवादं न। तत्र हिंदी भाषायां यः अर्थः यथा प्रदर्शितः स एव अर्थः, अथवा इदम् एवं विचारणीयं, हिंदी भाषा भाषिणा स्वमनसि यद् विचारितं तस्य विचारस्य प्रस्तुति आङ्ग्लभाषिभ्यः अपि तथैव स्यात्। ते अपि यथा हिन्दीभाषिणा स्वमनसि विचारितं तथैव आङ्ग्लभाषिणः मनसि अपि तथैव तस्य रिप्रेजेंटेशन स्यात्। तर्हि हिन्दीभाषातः आङ्ग्लभाषार्थं, हिन्दीभाषातः तमिळभाषार्थम् अपि क्रियते, सहैव संस्कृतभाषातः आङ्ग्लभाषार्थम् अपि क्रियते। एतत् तु यन्त्रानुवादे अस्ति। इतोपि नीतिशास्त्राणां विषये अपि अस्माकं शोधः अत्र प्रचलति इदानीं। नीतिशास्त्रं विदुरनीतिः अस्ति, चाणक्यनीतिः अस्ति, भर्तृहरेः नीतिशतकम् अस्ति। इतोपि बहुत्र बहुषु ग्रन्थेषु नीतिविषयकं ज्ञानं वर्तते संस्कृते। तर्हि तेषामपि उपयोगः कथं आधुनिकयुगार्थं कर्तव्यं तदपि एकम् अस्माकं शोधकार्यम् इदानीं प्रचलति अत्र। महोदय, भवत्या अस्माकं कृते अस्माकं कार्यक्रमार्थं समयः कल्पितः, तदर्थं भूरिशः धन्यवादः। नमो नमः। धन्यवादः। सम्यक्। दर्शकाः निश्चयेन एतेन संवादेन हर्षं गौरवं च अनुभवेयुः। सर्वेषां हर्षः एव अस्माकं पुरस्कारः। पुरस्कारान् तु प्राप्नुवन्ति अस्माकं प्रतिस्पर्धिनः ये स्वलेखन कौशलेन गीतानुवादस्पर्धायां भागं गृह्णन्ति। तर्हि अधुना अस्ति क्रमः चिरप्रतीक्षितस्पर्धागीतस्य परिणाम संसूचनस्य। दर्शकाः, चलते चलते मेरे ये गीत याद रखना इति गीतस्य अनुवादाय सपरिष्कारं स्पर्धां विजयते तिरुपतिस्थः डॉक्टर रुरुकुमार महापात्रः। गीतं च एतत् स्वमधुरस्वरेण अलङ्करोति अद्य पुनरेकवारं मुम्बईतः दत्तात्रेयः मेस्त्रीः। चलिते चलिते गीतकं मे त्वं स्मरता कदाचिन्नार्तावदता कदाचिन्नार्तावदता। चलिते चलिते गीतकं मे त्वं स्मरता कदाचिन्नार्तावदता कदाचिन्नार्तावदता। उदिते मुदिते एवं हि त्वं गायन्ति भवता कदाचिन्नार्तावदता कदाचिन्नार्तावदता।
भूयस् त्वमहं क्वचिनुं पाव अञ्चले वासन्ते श्रान्तौ शैव हीह प्रीणानौ भूयस् त्वमहं क्वचिनुं पाव अञ्चले वासन्ते श्रान्तौ शैव हीह असकृच्च स्वप्नान् त्वम् इत्थं सञ्जयतात् कदाचिन्नार्ता वदतात् कदाचिन्नार्ता वदतात् चलिते चलिते गीतकं मे त्वं स्मरता कदाचिन्नार्ता वदतात् कदाचिन्नार्ता वदतात् विचरन् मध्ये मार्गं प्रिये विच्छिन्नोऽहं चेत् अनुभूयेतैष त्वया जीवनशून्योऽध्वा विचरन् मध्ये मार्गं प्रिये विच्छिन्नोऽहं चेत् अनुभूयेतैष त्वया जीवनशून्योऽध्वा आयासं त्वम् इत्थं मां भयतात् कदाचिन्नार्ता वदतात् कदाचिन्नार्ता वदतात् चलिते चलिते गीतकं मे त्वं स्मरता कदाचिन्नार्ता वदतात् कदाचिन्नार्ता वदतात् उदिते मुदिते एवं हि त्वं गायन्ति भवतात् कदाचिन्नार्ता वदतात् कदाचिन्नार्ता वदतात् वर्धापनम् अस्तु अत्र संलग्नेभ्यः सर्वेभ्यः सर्वेषामपि एतस्यां भवेत् सहभागिता एतन्निमित्तं प्रस्तूयते पुनः अपि अग्रिमप्रयासाय चितं नवीनं गीतम् एतत् सीने में जलन आंखों में तूफान सा क्यों है इस शहर में हर शख्स परेशान सा क्यों है। प्रियाः दर्शकाः, एतस्य गीतस्य गेयतानुकूलं मौलिकानुवादम् एतस्य मासस्य 14 दिनाङ्कं यावत् प्रेषयन्तु इति प्रार्थये। प्रार्थयामः पुनः च विरमामः यतः आनन्दमग्नाः अपि वयं समयावधिं विस्मर्तुं न शक्नुमः। तर्हि अनुज्ञापयन्तु अग्रिमे सप्ताहे पुनरागमनाय। तावत् भवेत् सर्वेभ्यः मङ्गलम्। नमो नमः। विचरन् मध्ये मार्गं प्रिये विच्छिन्नोऽहं चेत् अनुभूयेतैष त्वया जीवनशून्योऽध्वा विचरन् मध्ये मार्गं प्रिये विच्छिन्नोऽहं चेत् अनुभूयेतैष त्वया जीवनशून्योऽध्वा आयासं त्वम् इत्थं मां भयतात् कदाचिन्नार्ता वदतात् कदाचिन्नार्ता वदतात् चलिते चलिते गीतकं मे त्वं स्मरता कदाचिन्नार्ता वदतात् कदाचिन्नार्ता वदतात् उदिते मुदिते एवं हि त्वं गायन्ति भवतात् कदाचिन्नार्ता वदतात् कदाचिन्नार्ता वदतात्।